దిగ్దేవత ఋషిదేవత నమస్కారము. ఓం నమః ప్రాచ్యే దిశేయాశ్చ దేవత ఏతస్యాం పృథివసంత్యేతాభ్యశ్చ నమో నమో దక్షిణాయే దిశేయాశ్చ దేవత ఏతస్యాం పృథివసంత్యేతాభ్యశ్చ నమో నమః ప్రతీచ్యే దిశేయాశ్చ దేవత ఏతస్యాం పృథివసంత్యేతాభ్యశ్చ నమో నమః ఉదీచ్యే దిశేయాశ్చ దేవత ఏతస్యాం పృథివసంత్యేతాభ్యశ్చ నమో నమః ఊర్ధ్వాయే దిశేయాశ్చ దేవత ఏతస్యాం పృథివసంత్యే ताभ्यश्च नमो नमो धर्मां नमो नमो धरायै दिशयाश्च देवता एतस्यां पृथुवसन्ते ताभ्यश्च नमो नमो वान्तरायै दिशयाश्च देवता एतस्यां पृथुवसन्ते ताभ्यश्च नमो नमो गङ्गायमुनयोर्मध्ये ये वसन्ति ते मे प्रसन्नात्मानश्चिरञ्जीवितं वर्धयन्ति नमो गङ्गायमुनयोर्मुनिभ्यश्च नमो नमो गङ्गायमुनयोर्मुनिभ्यश्च नमः संध्यायै नमः सावित्र्यै नमः गायत्र्यै नमः सरस्वत्यै नमः सर्वाभ्यो देवताभ्यो नमः देवेभ्यो नमः ऋषिभ्यो नमः मुनिभ्यो नमः गुरुभ्यो नमः मातृभ्यो नमः पितृभ्यो नमः कामोगार्षीन् मन्युरगार्षीन् नमो नमः पृथिव्यामस्तेजो वाजुराकाशात् ॐ नमो भगवते वासुदेवाय यागं सदा सर्वभूतानि चाराणि स्थावराणि च सायं रात्रिर्नमस्यन्ते सामा सन्ध्याभिरक्षतो शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषी ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनः ब्रह्मण्यः पुण्डरीकाक्षो ब्रह्मण्यो विष्णुरच्युतः नमो ब्रह्मण्य देवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः ॐ उत्तमे घरे जाते भूम्यां पर्वतमूर्धनि ब्राह्मणेभ्योऽभ्यनुज्ञाता गच्छदेव यथा सुखं स्तुतो मया वरदा वेदमाता प्रचोदयन्ति पवने द्विजाता आयुः पृथिव्यां द्रविणं ब्रह्मवत्ति सम्मह्यं दत्त्वा प्रजातं ब्रह्मलोकम् नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोर्बाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः भूम्याकाशादिपितृमातृवन्दनमो इदं द्यावापृथिवी सत्यमस्तु विधर्मातर्यतिषु बभ्रुवेवां भूतं देवानां नवमेवोभिः विद्यामेषं ऋतुनं चेतदानम् आकाशात् पततं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रतिगच्छति सर्ववेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं पुरुष आप्नोति स्तुत्वा देवं जनार्दनं वासनाद्वासुदेवस्य वासितन्ते जगत्त्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते।